ॐ द्रां दत्तात्रेयाय नमः ॐ नमो भगवते दत्तात्रेयाय सच्चिदानन्दविग्रहाय दृश्यवतादिगुणकाय नित्यशुद्धबुद्धिमुक्तस्वभाय सङ्गतो याक्षमात्रेण प्रकृतिप्रवर्तकाय जाया व्यक्तात्मने भूतमहेश्वराय सद्धर्ममन्त्रार्थाय योगमायाति भिक्षुरताय शुद्धसत्त्वस्वरूपाय अच्युताय भवबन्धं विमोचनाय विमोचनाय पापविशुद्धासक्तश्रमोक्तिच्युतकर्मणि साधय साधय श्रीमन् साधरसम्पदं देहि देहि सद्गुरुं गुरुपः सत्या श्रवणाद्याभ्यासपूर्वक वितर वितरा अलक्ष्मी लक्ष्म विपोक्षादी परह परह श्रीहरे डाकिनी जहि जहि क्लेशकर्म विपाशवर्जिता क्लेश ऋषिकेश नाशय दोशदा प्रमांद्रििया वशी कुरु वशिकुरु वशिकुरु सर्वा सौभाग्याभ्यासंचल मन आकर्षयाकर्षय संगराग देशो विदेश विदेशय आप्त काम शत्रून उच्चाटय उच्चाटय कल्पनातीतुष्कृतकंभय स्तंभ सुषेना सुसुर भाव मरज मरज तत्त सुदर्शनं व्याध्यास्त्यादियोगा सर्गां छमय छमय मृत्युञ्जय प्रमादमृत्युं विद्रावय विद्रावय विभुक्तहृतये ग्रन्थिं भिन्दे भिन्दे निःसंशय सर्वसंशयानि छिन्दे छिन्दे निसर्वान् दुर्वासनां वारय वारय प्रियाकारकलफलसम्पृष्टज्ञानाग्निदाह्यकर्मणि दहदह पाशविमोचय पाशां स्त्रोटज स्त्रोटय आदित्यवर्णात्मस्वरूपप्रदर्शेन स्ववेतन स्ववेतन नियोजय नियोजय जय जय भवन् सुदर्शनवर्धया दत्तात्रेय नमस्ते नमस्ते इति पञ्चशतार्थजोदाक्ष्या नमूलोकले अर्थं तस्य मच्छन्ति देहस्त्रियाय तस्कराः अब्भादर्पोजयो घोराजे चाविद्यानिषाचराः यो हे योगभूचरा ज्ञानभूचरा खेचरा अपि अनन्तारायाकरा भूतग्रहा कृततरा अपि याश्च तृष्णादि राक्षस्यो दुर्भरा भैरवा अपि हेत त्रिविधा ख्याता वेतालो लोकसंविदः महामोहाभिरज्ञो ब्रह्मराक्षसो द्विपाहृतिः शाकिनी डाकिनी चापि यक्षालपिशाचकाः दूरादेव पलायन्ते तेऽपि मालाभृतो द्रुतं लभ्या परमभक्तिप्रज्ञापिनः दत्तात्रेयं परमदत्त्यात्पदं देवः सुदुर्लभं सुदुर्लभम् ॐ नम ॐ द्रां दत्तात्रेयाय नमः ॐ नमो भगवते दत्तात्रेयाय सच्चिदानन्दविग्रहाय दृश्यवतादिगुणकाय नित्यशुद्धबुद्धिमुक्तस्वभाय सङ्गतो याक्षमात्रेण प्रकृतिप्रवर्तकाय जाया व्यक्तात्मने भूतमहेश्वराय सद्धर्म शुद्ध सद्धर्मंत्रा योगमायातीक्षुताय शुद्धसत्वस्वूपाच्युतायध विमोचनाय विमोचनाय पाप विशुद्धा सक्त चित कर्मणि साधय साधय श्रीमन साधर देहि देहि सद्गु गुरप्रवण्याभ्यासपूर्वक भक्ति वितर वितरा अलक्ष्मी लक्ष्य विपोक्षादी परह पिहरा श्रीहरे डाकिनी जहि जहि क्लेशकर्म विपाशवर्जिता क्लेशन्नाशय नाशय ऋषिकेश दोषदृष्ट्या प्रमाथन्द्रििया वशिकु वशि सर्वान् सौभाग्याभ्यासंचल मन आकर्षयाकर्षय संगराग देशो विदेश विदेशय आप्त काम कामादि शून कल्पनातीत दुष्कृत कल्पना स्तंभ स्तंभ सुषिनासुर भाव मारज मारज सप्त सुदर्शनं व्याध्यास्त्यादियोगसर्गां छमज छमय मृत्युञ्जय प्रमादमृत्युं विद्रावय विद्रावय विमुक्तहृतये ग्रन्थिं भिन्दे भिन्दे निःसंशय सर्वसंशयानि छिन्दे छिन्दे निसर्वान् दुर्वासनां वारय वारय प्रियाकारकलफलसम्पृष्टज्ञानाग्निदाह्यकर्मणि दहदह पाशविमोचय पाशां स्त्रोटय स्तोटय आदित्यवर्णात्मस्वरूपप्रदर्शेन स्ववेतन स्ववेतन नियोजय नियोजय जय जय भवन् सुदर्शनवर्धया दत्तात्रेय नमस्ते नमस्ते इति पञ्चशतार्थजोदाक्ष्या नमूलोकले अर्थं तस्य मच्छन्ति देहस्त्रियाय तस्कराः अब्बादर्पोजयो घोराये चाविद्यानिषाचराः यो हे योगभूचरा ज्ञानभूचरा खेचरा अपि अनन्तारायाकरा भूतग्रहा कृततरा अपि याश्चतृष्णादि राक्षस्यो दुर्भरा भैरवा अपि हेत त्रिविधा ख्याता वेतालो लोकसंविदः महामोहाभिरज्ञो ब्रह्मराक्षसो द्विपावृधिः शाकिनी डाकिनी चापि यक्षालप्यशाचकाः दूरादेव पलायन्ते तेऽपि मालाभृतो द्रुतं श्रीशुद्धक्रमतो लभ्या परमभक्तिप्रज्ञापिनः दत्तात्रेयं परमदत्त्यात्पदं देवः सुदुर्लभं सुदुर्लभम् ॐ नम ॐ द्रां दत्तात्रेयाय नमः ॐ नमो भगवते दत्तात्रेयाय सच्चिदानन्दविग्रहाय दृश्यवतादिगुणकाय नित्यशुद्धबुद्धिमुक्तस्वभाय सङ्गतो याक्षमात्रेण प्रकृतिप्रवर्तकाय जाया व्यक्तात्मने भूतमहेश्वराय सद्धर्म मंत्रार्थाया, शुद्ध सत्व स्वरूपाय अच्युताय शुद्धसत्वस्वूपाच्युताय विमोचनाय विमोचनाय पाप विशुद्धा श्रमोति चुतर्मणि साधय साधय श्रीमन साधर देहि देहि सद्गु गुरप्त श्रवण्भ्याकत वितर वितरा अलक्ष्मी लक्ष्य परिहर श्री हरे श्रीहरे डाकिनी जहि जहि क्लेशकर्म विपाशवर्जिता क्लेशनाशय नाशय ऋषिकेश दोषदृष्ट्या प्रमांद्रििया वशिकुर वशिकु सर्वांतरयान मनः मन आकर्षयाकर्षय संगराग देशो विदेश विदेशय आप्त काम शून उच्चाट उच्चाटय कल्पनातीतुष्कृतकंभय कल्पना स्तंभ सुषेना सुसुर भाव मारज मारज तत्त सुदर्शनं व्याध्रास्त्यादियोगसर्गां छमज छमज मृत्युञ्जय प्रमादमृत्यं विद्रावय विद्रावय विमुक्तहृतये ग्रन्थिं भिन्दे भिन्दे निःसंशय सर्वसंशयानि छिन्दे छिन्दे निसर्वान् दुर्वासनां वारय वारय क्रियाकारकलफलसम्पृष्टज्ञानाग्निदाह्यकर्मणि दहदह पाशविमोचय पाशांस्त्रोटय स्त्रोटय स्त्रोट आदित्यवर्णात्मस्वरूपप्रदर्शेन स्ववेतन स्ववेतन नियोजय नियोजय जय जय भवन् सुदर्शनवर्धया दत्तात्रेय नमस्ते नमस्ते इति पञ्चशतार्थजोदाक्षा न मूलोकले अर्थं तस्य मच्छन्ति देहस्त्रियाय तस्कराः अब्भादर्पोजयो घोराजे चाविद्यानिषाचराः हे योगभूचरा ज्ञानभूचरा खेचरा अपि अनन्तारायाकरा भूतग्रहा कृततरा अपि याश्च तृष्णादि राक्षस्यो दुर्भरा भैरवा अपि हेत त्रिविधा ख्याता वेतालो लोकसंविदः महामोहाभिरज्ञो ब्रह्मराक्षसो द्विपाभृदिः शाकिनी डाकिनी चापि यक्षालप्यशाचकाः दूरादेव पलायन्ते तेऽपि मालाभृतो श्रीशुद्धक्रमतो श्रीशुद्धक्रमदो लभ्या परमभक्तिप्रज्ञापिनः दत्तात्रेयं परमदत्त्यात्पदं देवः सुदुर्लभं सुदुर्लभम् ॐ नम ॐ द्रां दत्तात्रेयाय नमः ॐ नमो भगवते दत्तात्रेयाय सच्चिदानन्दविग्रहाय दृश्यवतादिगुणकाय नित्यशुद्धबुद्धिमुक्तस्वभाय सङ्गतो याक्षमात्रेण प्रकृतिप्रवर्तकाय जाया व्यक्तात्मने भूतमहेश्वराय सद्धर्ममन्त्रार्थाय योगमायाति विक्षुर्ताय शुद्धसत्त्वस्वरूपाय अच्युताय भवबन्धं विमोचनाय विमोचनाय पापविशुद्धासक्तश्रमोक्तिच्युतकर्मणि साधय साधय श्रीमन्साधरसम्पदं देहि देहि सद्गु गुरप्रवण्याभ्यासपूर्वक भक्ति वितर वितरा ओ लक्ष्मी अलक्ष्मीलक्ष परिहर परिहरा श्रीहरे डाकिनी जहि जहि क्लेशकर्म विद्यता क्लेशन्नाशय नाशय दृष्ट्या दोषदृष्ट्या प्रमाथ्रििया वशि कुरु वशिकुरु सर्वान्तरयामिन् सौभाग्याभ्यावसञ्चलं मनः आकर्षयाकर्षय सङ्गरागद्वेषो विद्वेषय विद्वेषय आप्तकामकामादिशत्रून् उच्चाटय उच्चाटय कल्पनातीतदुष्कृतकल्पनास्तम्भयस्तम्भय सुरोषेणासुरभावं मारज मारज तत्तसुदर्शनं व्याध्यास्त्यादियोगसर्गां छमय छमय मृत्युञ्जय प्रमादमृत्यं विद्रावय विद्रावय विमुक्तहृतये ग्रन्थिं भिन्दे भिन्दे निःसंशय सर्वसंशयानिं छिन्दे छिन्दे निसर्वान् दुर्वासनां वारय वारय प्रियाकारकलफलसंपृष्टज्ञानाग्निदाह्यकर्मणि दहदह पाशविमोचय पाशांस्त्रोटय स्त्रोटज स्त्रोट आदित्यवर्णात्मस्वरूपप्रदर्शेन स्ववेतन स्ववेतन नियोजय नियोजय जय जय भवन् सुदर्शन वर्धया दत्तात्रेय नमस्ते नमस्ते इति पञ्चशतार्थजोदाक्ष्या तस्य मुश्यन्ति देहस्त्रियाय तस्कराः अब्भादर्पोजयो घोराये चाभिविद्यानिषाचराः हे योगभूचरा ज्ञानभूचरा खेचरा अपि अनन्तारायाकरा भूतग्रहा कृततरा अपि याश्च तृष्णादि राक्षस्यो दुर्भरा भैरवा अपि ये वेतालो लोकसंविदः महामोहाभिरज्ञो ब्रह्मराक्षसो द्विपाहृतिः शाकिनी डाकिनी चापि यक्षालपिशाचकाः दूरादेव पलायन्ते तेऽपि मालाभृतो श्रीशुद्धक्रमतो श्रीशुद्धक्रमदो लभ्या परमभक्तिप्रज्ञापिनः दत्तात्रेयं परमदत्त्यात्पदं देवः सुदुर्लभम् सुदर्लभं ओ नमती ओम द्रां दत्ताे नमः ओम नमो भगवते दत्तात्रेयाय सच्चिदानंद विग्रहाय दृश्यता दिगुनकाय बुद्धि मुक्तस्वभा संगतो या क्षमा प्रवर्तकाय जाया व्यक्तात्मने भूतमहेश्वराय सद्धर्ममन्त्रार्थाय योगमायाति विक्षुरताय शुद्धसत्त्वस्वरूपाय अच्युताय भवबन्धं विमोचनाय विमोचनाय पापविशुद्धासक्तश्रमोक्तिच्युतकर्मणि साधय साधया श्रीमन साधर संपदम देहि, दे सगुर गुरुपस्त श्रवण्भ्यासपूर्वक भक्ति वितर वितरा अलक्ष्मी लक्ष विपोक्षादी परिहर परिहर श्रीहरे डाकिनी जहि जहि क्लेशकर्म विपाशवर्जिता क्लेशन्नाशय नाशय ऋषिकेश दोषदृष्ट्याया प्रमांद्रििया वशी कुर वशिकु सर्वांतरया सौभाग्याभ्यासंचल मन आकर्षयाकर्षय संगराग देशो विदेश विदेशय आप्तकामकामादिशत्रून् उच्चाटय उच्चाटय कल्पनातीतदुष्कृतकल्पनास्तम्भय स्तम्भय सुरुषेणासुरभावं मारज मारज तत्त सुदर्शनं सर्गां छमय छमय मृत्युञ्जय प्रमादमृत्यं विद्रावय विद्रावय विमुक्तहृतये ग्रन्थिं भिन्दे भिन्दे निःसंशय सर्वसंशयानि छिन्दे छिन्दे निसर्वान् दुर्वासनां वारय वारय प्रियाकारकलफलसंपृष्टज्ञानाग्निदाह्य कर्मणि दहदह पाशविमोचय पाशां स्तोटय स्तोटय आदित्यवर्णात्मस्वरूपप्रदर्शेन स्ववेतन स्ववेतन नियोजय नियोजय जय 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 भवन सुदर्शन वर्धजा दत्तात्रेय नमस्ते नमस्ते इति पंचशतार्थ जो दाक्षान मूलोगले अर्थम तस्य मुष्यंति देहस्त्रियाय तस्कराः अभादरपोजयो घोराजे चाविद्यानिशाचराः ये योग भूचरा ज्ञान भूचरा खेचरा अपि अनन्तारायाकरा भूतग्रहा कृततरा अपि याश्चतृष्णादि राक्षस्यो दुर्भरा भैरवा अपि एतत् त्रिविधा ख्यातावेतालो लोकसंविदः महामोहाभिरज्ञो ब्रह्मराक्षसो द्विपावृधिः शाकिनी डाकिनी चापि यक्षालपिशाचकाः दूरादेव पलायन्ते तेऽपि मालाभृतो धृतं श्रीशुद्धक्रमतो लभ्या परमभक्तिप्रज्ञापिनः दत्तात्रेयं परमदत्त्यात्पदं देवः सुदुर्लभं सुदुर्लभम् ॐ नम ॐ द्रां दत्तात्रेयाय नमः ॐ नमो भगवते दत्तात्रेयाय सच्चिदानन्दविग्रहाय दृश्यवतादिगुणकाय नित्यशुद्धबुद्धिमुक्तस्वभाय सङ्गतो याक्षमात्रेण प्रकृतिप्रवर्तकाय जाया व्यक्तात्मने भूतमहेश्वराय सद्धर्ममन्त्रार्थाय योगमायाति भिक्षुरताय शुद्ध शुद्धसत्त्वस्वरूपाय अच्युताय भवबन्धं विमोचनाय विमोचनाय पापविशुद्धा पापविशुद्धासक्तश्रमोक्तेच्युतकर्मणि साधय साधय श्रीमन् श्रीमन्साधरसम्पदं देहि देहि सद्गुरुं गुरुपः सत्या श्रवणाद्याभ्यासपूर्वकं भवत भक्तिं वितर वितरा अलक्ष्मी लक्ष्म परिहरा परिहरा। श्री हरे संभावनादि डाकिनी जहि जहि क्लेशकर्म विपाशवर्जिता क्लेशादोषदृ नाशय वशिकुरु वशिकुरु कुरु वशिकु सर्वांतरया सौभाग्याभ्यासंचल मनः आकर्षयाकर्षय संगराग देशो विदेश विदेशय आप्त काम श्रून उच्चाटय उच्चाट मारज मारज सुषिनासुर भाव व्याध्यास्त्यादि योगा सर्गाम व्याध्यासर्गा छमज मृत्युञ्जय प्रमादमृत्तं विद्रावय विद्रावय विभुक्तहृतये ग्रन्थिं भिन्दे भिन्दे निःसंशय सर्वसंशयानि छिन्दे छिन्दे निसर्वान् दुर्वासनां वारय वारय क्रियाकारकलफलसम्पृष्टज्ञानाग्निदाह्यकर्मणि दहदः पाशविमोचय पाशां स्त्रोटय स्त्रोटय आदित्यवर्णात्मस्वरूपप्रदर्शेन स्ववेतन स्ववेतन नियोजय नियोजय जय जय भवन् सुदर्शनवर्धया दत्तात्रेय नमस्ते नमस्ते इति पञ्चशतार्थयो दाक्षा नूलोकले अर्थं तस्य मच्छन्ति देहस्त्रियाय तस्कराः भादर्पोजयो घोराजे चापि विद्यानिषाचराः हे योगभूचरा ज्ञानभूचरा खेचरा अपि अनन्तारायाकरा भूतग्रहा कृततरा अपि याश्चतृष्णादि राक्षस्यो दुर्भरा भैरवा अपि एतत्त्रिविधा वेतालो लोकसंविदः महामोहाभिरज्ञो ब्रह्मराक्षसो द्विपावृधिः शाकिनी डाकिनी चापि यक्षालप्यशाचकाः दूरादेव पलायन्ते तेऽपि मालाभृतो श्रीशुद्धक्रमतो लभ्या परमभक्तिप्रज्ञापिनः दत्तात्रेयं परमदत्त्यात्पदं देवः सुदुर्लभं सुदुर्लभम् ॐ नम इति ॐ द्रां दत्तात्रेयाय नमः ॐ नमो भगवते दत्तात्रेयाय सच्चिदानन्दविग्रहाय दृश्यवतादिगुणकाय नित्यशुद्धबुद्धिमुक्तस्वभाय सङ्गतो याक्षमात्रेण प्रकृतिप्रवर्तकाय जाजा व्यक्तात्मने भूतमहेश्वराय सद्धर्म शुद्ध सत्व भव शुद्धसत्वस्वूपाच्युतायध विमोचनाय विमोचनाय पाप विशुद्धा सक्त कर्मणि साधय साधय श्रीमन साधर देहि देहि भवत गुरपस््रवणसपूर्वकत वितर वितरा अलक्ष्मी लक्ष्य परिहर परिहरा श्री हरे संभावनादि डाकिनी जहि जहि क्लेशकर्म विद्यता क्लेश नाशय दृष्ट्या दोषदृष्ट्या प्रमाथ्रिया वशिकुर मनः सर्वान् सौभाग्याभ्यासंचल संगराग देशो संगरागद्वेश विवेश आप्त काम कल्पनातीत दुष्कृत उच्चाटय कलनातीतुष्कृतकनातंभय स्तंभ सुषीनासुर सुरभावम् मरज मरज सप्त सुदर्शनं व्याधास्त्यादियोगसर्गां छमय छमय मृत्युञ्जय प्रमादमृत्युं विद्रावय विद्रावय विभुक्तहृतये ग्रन्थिं भिन्दे भिन्दे निःसंशय सर्वसंशयानि छिन्दे छिन्दे निसर्वान् दुर्वासनां वारय वारय प्रियाकारकलफलसम्पृष्टज्ञानाग्निदाह्यकर्मणि दहदह पाशविमोचय पाशां स्त्रोटय स्तोटय आदित्यवर्णात्मस्वरूपप्रदर्शेन स्ववेतन स्ववेतन नियोजय नियोजय जय जय भवन् सुदर्शन वर्धया दत्तात्रेय नमस्ते नमस्ते इति पञ्चशतार्थजोदाक्ष्या नमूलोकले अर्थं तस्य मच्छन्ति देहस्त्रियाय तस्कराः घोराजे घोराये चाभिविद्यानिषाचराः हे योगभूचरा ज्ञानभूचरा खेचरा अपि अनन्तारायाकरा भूतग्रहा कृततरा अपि याश्चतृष्णादि राक्षस्यो दुर्भरा भैरवा अपि एतत्त्रिविधा ख्याता वेतालो लोकसंविदः महामोहाभिरज्ञो ब्रह्मराक्षसो द्विपावृधिः शाकिनी डाकिनी चापि यक्षालपिशाचकाः दूरादेव पलायन्ते तेऽपि मालाभृतो श्रीशुद्धक्रमतो लभ्या परमभक्तिप्रज्ञापिनः दत्तात्रेयं परमदत्त्यात्पदं देवः सुदुर्लभं सुदुर्लभम् ॐ नम इति